वीरः हनुमान् रामाञ्जनेययोः युद्धम्। अयोध्यायां कदाचित् रामः मन्त्रिभिः सामन्तैः च सह उपविष्टवान् आसीत्। तदा महर्षिः विश्वामित्रः सभां प्रविश्य, राम, काशिकापुर्याः राजा ययातिः गर्वान्धः सन् मम अपमाननं कृतवान् अस्ति। तस्य राजाधमस्य वधः करणीयः भवता। गुरोः मम आज्ञा एषा इति उक्त्वा ततः निर्गतवान्। विश्वामित्रस्य आज्ञां श्रुत्वा रामः आश्चर्यचकितः, यतः ययातिः विधेयः धर्माचारतत्परः च। सः नान्येन मार्गेण काशीराज्यं परिपालयन् आसीत्। विश्वामित्रः तु विविधानि शस्त्राणि दत्तवान्। बलम् अतिबलं चेति उभे विद्ये बोधितवान् आसीत् अपि। अतः रामः काशीराजस्य वधं कर्तुं न शक्नोति, विश्वामित्रस्य वचनं तिरस्कर्तुम् अपि नार्हति। किं कर्तव्यताविमूढः रामः राजसभां तत्क्षणे एव परिसमाप्य अन्तरङ्गमन्दिरं गतवान्। तत्र सुमन्त्रम् आहूय, मन्त्रिवर्य, गुरोः विश्वामित्रस्य आज्ञा परिपालनीया एव। अतः मया ययातेः वधः करणीयः एव। किन्तु अहम् एतदर्थं प्रजानां रक्तपातं न इच्छामि। तदर्थं तेन राज्ञा सह बाहुयुद्धं करिष्यामि। अतः भवान् तं प्रति वार्तां प्रेषयतु यत् वधार्थम् अहम् आगच्छन् अस्मि इति आज्ञापितवान् च। वस्तुस्थितिः तु एषा। कदाचित् प्रजाः आगत्य काशीराजं ययातिं निवेदितवत्यः यत् अरण्यात् आगतः गजसमूहः अन्ये वन्यमृगाः च अस्माकं ग्रामान् प्रविश्य क्षेत्रस्थानि सस्यानि गृहाणि च नाशयन्तः अस्मान् पीडयन्ति इति। प्रजावत्सलः ययातिः तत्क्षणे एव प्रजानां कष्टस्य निवारणार्थं ततः प्रस्थितवान्। तस्मिन् एव समये अरण्यमार्गेण महर्षिः विश्वामित्रः गच्छन् आसीत्। मृगायागमनव्यग्रः ययातिः रथेन वेगेन गच्छन् विश्वामित्रस्य आगमनं न लक्षितवान्। एतेन मम घोरम् अपमाननं जातम् इति भावयन् विश्वामित्रः दर्शनमात्रेण येन अहं भक्त्या विनयेन च नमस्करणीयः आसम्, तं माम् उपेक्षया दृष्टवतः राजाधमस्य दुरहङ्कारिणः च एतस्य वधम् अहम् अवश्यं करिष्यामि इति प्रतिज्ञां कृत्वा क्रोधेन ज्वलन् रामसकाशं गत्वा ययातिवधम् आज्ञापितवान् आसीत्। ययातेः शासनकाले काशीराज्ये सर्वे सुखेन आसन्। तेषां सर्वाः इच्छाः राज्ञा पूरयन्ते स्म। तान् पुत्रवत् पश्यति स्म राजा। एतादृशस्य वधः गुरुणा किमर्थम् आदिष्टः इति विषयः तु बहुधा चिन्तनेन अपि रामेण न ज्ञातः। प्रष्टुं समयः एव यथा न प्राप्येत तथा त्वरया आज्ञां कृत्वा निर्गतवान् आसीत् विश्वामित्रः। रामदूतेन आनीतां वार्तां श्रुत्वा ययातिः नितरां भीतः। ययातेः पत्नी यशोधरा, तयोः दाम्पत्योः चन्द्राङ्गदः इति पुत्रः, चन्द्रमुखी चेति पुत्री च आस्ताम्। समग्रं कुटुम्बं रामे भक्तिमत् आसीत्। ययातेः वधार्थं रामः आगच्छन् अस्ति इति वार्तां सर्वत्र प्रसृता अभवत्। सर्वे शोकसागरे निमग्नाः अभवन्। किञ्चित् कालानन्तरं ययातिः दुःखं निगृह्य निरपराधः शरणार्थीम् अहं भवन्तं शरणं गतवान् अस्मि, मां रक्षतु कृपया इति रामम् एव प्रार्थयिष्यामि। रामः करुणामयः इति तु सुप्रसिद्धम्।
सः कदापि अन्याय्ये कृत्ये प्रवृत्तः न भवति, विना कारणं कमपि न पीडयति अपि। एतादृशः सः कथं वा अन्याय्यं कृत्यं सहेत? अहं निर्दोषी इति यदि सः जानीयात्, तर्हि अविचार्य कृतायाः गुरोः प्रतिज्ञायाः विरोधं कुर्यात् एव। वस्तुस्थितिम् अजानता तेन मम वधः प्रतिज्ञातः। अतः अहं प्रथमं तं दृष्ट्वा वस्तुस्थितिं निवेदयिष्यामि। ततः सर्वं सम्यक् भविष्यति। सः एव माम् एतस्मात् अपायात् रक्षिष्यति इति वदन् ततः प्रस्थितवान्। सपरिवारम् अयोध्यां प्रति अरण्यमार्गेण गच्छतः ययातेः अभिमुखं नारदः आगतवान्। सः ययातिमुखात् प्रवृत्तं समग्रं ज्ञात्वा मन्दहासपूर्वकम् उक्तवान्, मन्दमते, विपत्सम्भावनया भवतः बुद्धिः जडा जाता इति मन्ये। वचनपालने बद्धादरः रामः दर्शनमात्रेण एव भवतः वधं करिष्यति। तथापि अलं चिन्तया। इतः अञ्जनादेव्याः आश्रमं गच्छतु। तां शरणं गत्वा अभयं प्रार्थयतु। हनुमान् तस्याः पुत्रः खलु। सद्यः सः तत्रैव अस्ति। अतः अयोध्यां प्रति गमनस्य विचारं परित्यज्य अञ्जनादेव्याः आश्रमं गच्छतु इति। नारदस्य वचनम् अङ्गीकुर्वन् ययातिः अयोध्यागमनविचारं परित्यज्य ततः साक्षात् अञ्जनादेव्याः आश्रमं प्रति गतवान्। यदा सः आश्रमं प्राप्तवान्, तदा अञ्जनादेवी ध्यानं समाप्य उत्तिष्ठवती आसीत्। तां साष्टाङ्गं नमस्कृत्य, आर्ये शरणम् आगतः अस्मि। प्राणापायात् भीतं माम् अभयदानेन रक्षतु इति करौ योजयित्वा सकरुणं प्रार्थितवान् ययातिः। भोः, अलं चिन्तया। यावत् मम पुत्रः जीवति तावत् शरणागतेन केनापि किञ्चिदपि भीतिः प्राप्तव्याः नास्ति। अतः भवान् निश्चिन्तः भवतु इति उक्त्वा अभयं दत्तवती अञ्जनादेवी। तावता गन्धमादनपर्वतात् हनूमान् तत्र आगतवान्। ययातिः हनूमन्तम् अञ्जनां च प्रणम्य, मम नाम ययातिः इति। काशीराज्यस्य राजा अहम्। रामे भक्तिः श्रद्धा च अस्ति मम। अहम् इदानीम् अपायग्रस्तः अस्मि इति सभयं निवेदितवान्। तदा हनूमान् ययातिं भुजग्रस्तपूर्वकम् उत्थाप्य, महाराज, मम मात्रा अभयं दत्तं खलु। एवं स्थिते कुतः चिन्ता? मातृवचनपरिपालकः अहं भवतः रक्षणम् अवश्यं करिष्यामि। कापि भीतिः मास्तु भवतः इति उक्तवान्। तदा ययातिः, आञ्जनेय, रामः निरपराधम् अपि मां हन्तुम् आगच्छन् अस्ति इति उक्त्वा प्रवृत्तं समग्रं विस्तरेण निवेदितवान्। हनूमान् अञ्जनादेवी च श्रद्धया सर्वं श्रुतवन्तौ। सर्वस्य श्रवणस्य अनन्तरम् अञ्जनादेवी उक्तवती, अहो, अकार्यं कृतं मया। पूर्वापरविचारम् अविचार्य अभयं दत्तम् इति। तदा हनूमान् उक्तवान्, अम्ब, अलं चिन्तया। आर्तरक्षणं श्रेष्ठं धर्मकार्यं। यावत् अहं जीवामि तावत् शरणागतस्य ययातेः कोऽपि अपायः यथा न स्यात् तथा रक्षणं करिष्यामि इति। ययातये हनूमता अभयं दत्तम् इति वार्तां सर्वत्र प्रसृता। सा वार्ता अयोध्यां प्रति अपि गता, रामेण श्रुता। अन्तःपुरस्थया सीतया अपि एषा वार्ता श्रुता। सीता यदा चन्द्रशालायां स्थित्वा अधः पश्यन्ती आसीत्, तदा यशोधरा पुत्राभ्यां सह आगत्य, अम्ब, जानकी, पतिप्राणभिक्षया अहं रक्षणीया इति उच्चैः रुदती उक्तवती। आर्ये, भवत्याः पतिः हनूमतः आश्रये सकुशलं तिष्ठति इति वार्ता श्रुता।
अपूर्वम् आश्रयं प्राप्तवन्तं तं पीडयितुं कोऽपि न अर्हति। भवती पुत्राभ्यां सह अत्र तिष्ठतु इति उक्त्वा सीता यशोधराम् आदरेण स्वागतीकृत्य अन्तःपुरे वासार्थं योग्यां व्यवस्थाम् उपकल्पितवती। यशोधरायाः पुत्रौ दृष्टवत्याः सीतायाः मनसि अपि भावना उत्पन्ना यत् यदि एतादृशौ सुन्दरौ सुगुणौ पुत्रौ मम अपि स्यातां तर्हि वरम् अभविष्यत् इति। रामः धनुर्बाणादिकं धृत्वा ययातेः वधार्थं निर्गतवान्। तम् अनुसृत्य त्रयः सहोदराः मन्त्रिणः परिवारजनाः च गतवन्तः। ऋते रामात् सर्वे निरायुधाः आसन्। यदा रामः अभिमुखम् आगतः तदा हनुमान् महता आदरेण स्वागतवचनानि उक्त्वा अञ्जलिस्थानि पुष्पाणि रामस्य पादयोः अर्पितवान्। ततः सः रामं साष्टाङ्गं प्रणम्य रामचन्द्र प्रभो ययातिं दयया अनुगृह्णातु। सः निरपराधः। बलहीनस्य सज्जनस्य दण्डनं किं वीरस्य भवतः शोभते न खलु। कृपया रक्षतु तम् इति प्रार्थितवान्। तदा कुपितः रामः माम् एव कर्तव्यम् उपदिशति वा भवान् दिग्भवन्तम् इति वदन् हनूमन्तं पादेन प्रहृतवान्। ततः पतितः हनूमान् झटिति उत्थाय शिलामयतां गता यस्य पादस्य धूलेः स्पर्शात् अहल्या पवित्रा जाता तस्य पादस्य स्पर्शात् इदानीं मम शरीरं धन्यतां गतम्। मयि अपूर्वां शक्तिः उत्पन्ना अस्ति इति उक्तवान्। तदा रामः क्रोधेन आये अलं मिथ्या प्रशंसया ययातिं मह्यम् अर्पयतु। गुरोः विश्वामित्रस्य आज्ञां शिरसा वहन् तस्य वधार्थम् आगतवान् अस्मि अहम् इति उक्तवान्। राम गुरोः आज्ञायाः युक्तायुक्तताम् अपरिशील्य भवान् उद्युक्तः अस्ति। निरपराधस्य सज्जनस्य भक्तस्य वधः सर्वथा पापकरः। मात्रा ययातये अभयं दत्तम् अस्ति। मातृभक्तः अहं ययातिं रक्षिष्यामि एव। अतः मां हत्वा भवान् ययातेः वधं कर्तुम् अर्हति इति गम्भीरस्वरेण उक्त्वा हनुमान् उत्थितवान्। तत्क्षणे तस्य शरीरं पर्वताकारेण अवर्धत। तीक्ष्णः प्रकाशः तं परितः दृश्यते स्म। एतद्दृष्ट्वा रामः आये कियत् औद्धत्यं भवतः। भवान् कश्चन वानरः इति अहं चिन्तितवान् आसम्। मया सह युद्धं कर्तुम् उद्युक्तस्य भवतः कियत् धार्ष्ट्यम् इति पुनरपि क्रोधेन उक्तवान्। राम एतत् सर्वं भवतः पादयोः महिमा इति मया उक्तमेव खलु इति उक्तवान् हनूमान्। रामः धनुः गृहीत्वा बाणान् प्रयुक्तवान्। हनूमान् पुच्छं वर्धयित्वा परितः भ्रमयन् रामेण प्रयुक्तान् सर्वान् बाणान् विफलीकृतवान्। तत्समये विश्वामित्रः तत्र आगतवान्। यथा यथा रामः अस्त्राणां प्रयोगं करोति तथा तथा हनूमतः शरीरं वर्धते स्म। अतः रामेण धनुः आकाशाभिमुखं कृत्वा बाणाः प्रयोक्तव्याः अभवन्। एतद्दृष्ट्वा स्वशरीरं ह्रस्वीकृत्य हनूमान् भूमौ उपविशन् इदानीं माम् उद्दिश्य बाणान् प्रयोगे भवतः क्लेशः न स्यात् इति भावयामि इति उक्तवान्। तदा रामः क्रुद्धः सन् अये दर्पन्धि इदानीं रामबाणस्य प्रयोगं कुर्वन् अस्मि। एतेन भवतः आयुः मम कार्यं च समाप्तं भविष्यति इति वदन् चन्द्राकारकं बाणं हस्तेन गृहीतवान्। तदा विश्वामित्रः धावन् रामसमीपम् आगत्य राम अलं युद्धेन हनूमति प्रसन्नः भवतु। एतत् सर्वं दृष्टवतः मम अहङ्कारः अपगतः। ययातेः दोषः कोऽपि नास्ति अत्र
इति उक्तवान्। तदा रामः अनङ्गीकारपूर्वकं शिरः चालयन्, गुरुवर्य, अस्त्रं हस्ते अस्ति, एतत् क्षणे एव भवतः आज्ञां निर्वर्तयिष्यामि, कृपया मा निवारयतु इति विश्वामित्रं प्रार्थितवान्। अनन्तरं सः धनुषि रामबाणं नियोज्य हनूमन्तं लक्ष्यीकृत्य गृहीत्वा, आञ्जनेय, इदानीं वा अहङ्कारं परित्यज्य ययातिं मह्यम् अर्पयतु, आत्मनः रामसेवकत्वं रक्षतु, अन्यथा प्राणैः वियोगं प्राप्तुं सिद्धः भवतु इति उक्तवान्। तदा हनुमान्, पूर्वम्, इदानीम्, अग्रे चापि अहं रामसेवकः एव। शरणागतं यः परित्यजति सः कथं रामसेवकः भवितुम् अर्हति? अतः शरणागतरक्षणार्थम् अहं प्राणान् अर्पयितुं सिद्धः एव। अतः बाणम् अविलम्बेन मुञ्चतु, पूर्णहृदयेन भवतः बाणं स्वागतीकरोमि इति वदन् वक्षस्थलं द्विधा विभज्य रामाभिमुखं स्थितवान्। रामः बाणं प्रयुक्तवान्। स च बाणः हनूमतः वक्षस्थलं प्रविश्य अदृश्यः अभवत्। तदा प्रकाशमाना रामाकृतिः तत्र दृष्टा। एतत् अपूर्वं दृश्यं दृष्ट्वा सर्वे आश्चर्यचकिताः। रामः धनुः अधः स्थापयित्वा, आञ्जनेय, अजेयः भवान्, अद्य युद्धे जगदेकवीरः अपि अहं पराजितः अभवम् इति विषादेन उक्तवान्। हनुमान् विदीर्णस्य वक्षस्थलस्य पार्श्वद्वयं यदा परित्यक्तवान्, तदा हृदयं यथा पूर्वं सम्मिलितम् अभवत्। राम, अत्र कस्यापि जयः अपजयः वा नास्ति। भवता प्रयुक्तम् अस्त्रं मद्हृदयस्थः भवान् एव परिगृहीतवान्। तत् अस्त्रं भवती एव लीनं जातम्। अत्र मम वैशिष्ट्यं किमपि नास्ति इति वदन् हनुमान् विनयेन रामं नमस्कृतवान्। विश्वामित्रः हनूमतः समीपम् आगत्य, आञ्जनेय, भवतः शरणागतरक्षणप्रवृत्तिः नितरां श्लाघ्या। महावीरस्य रामस्य अपि विरोधं तृणीकृत्य भवान् प्रतिज्ञापालनार्थं प्रवृत्तः वीराधिवीरः भवान्, वीरः हनूमान् इति भवतः नाम अन्वर्थम् अस्ति। भवतः कीर्तिः त्रिषु लोकेषु चिरस्थायिनी भविष्यति। चिरञ्जीवी भवतु भवान् इति हनूमतः श्लाघनं कृतवान्। हनूमान् रामं तत्परिवारजनान् च नमस्कृत्य तान् सर्वान् ससन्तोषं प्रतिप्रेषितवान्। ततः गन्धमादनपर्वतम् उद्दिश्य तपसः निमित्तं गतवान्। अनुवर्तते।